श्री कुबेर अष्टोत्तर ॐ कुबेराय नमः ॐ धनधाय नमः ॐ श्रीमदे नमः ॐ यक्षेशाय नमः ॐ कुहेकेश्वराय नमः ॐ निधीशाय नमः ॐ शङ्करसखाय नमः ॐ महालक्ष्मीनिवासभुवाय नमः ॐ महापद्मनिधीशाय नमः ॐ पूर्णाय नमः ॐ पद्माधीशाय नमः ॐ शङ्ख्याखिनिधिनाथाय नमः ॐ मखरानिधिप्रियाय नमः ॐ सुखसमृद्धिनिधिनायकाय नमः ॐ मुकुन्दनिधिनायकाय नमः ॐ कुन्दाक्यनिधिनाथाय नमः ॐ नीलनित्यादिपाय नमः ॐ महते नमः ॐ वरनित्यादिपाय नमः ॐ पूज्याय नमः ॐ लक्ष्मीसाम्राज्यदायकाय नमः ॐ इलपिलापतये नमः ॐ कोशाधीशाय नमः ॐ कुलोचिताय नमः ॐ अश्वरूपाय नमः ॐ विश्ववन्द्याय नमः ॐ विशेषज्ञाय नमः ॐ विशारदाय नमः ॐ नळकूबरनाथाय नमः ॐ मणिग्रीवपीत्रे नमः ॐ गूढमन्त्राय नमः ॐ वैश्रवणाय नमः ॐ चित्रलेखाप्रियाय नमः ॐ एकपिङ्काय नमः ॐ अळकाधीशाय नमः ॐ पौलस्थाय नमः ॐ नरवाहनाय नमः ॐ कैलासशैलनिलयाय नमः ॐ राजदाय नमः ॐ रावणाग्रजाय नमः ॐ चित्रचैत्ररथाय नमः ॐ विद्यानविहाराय नमः ॐ विहारसुकुतूहलराय नमः ॐ महोत्सवाय नमः ॐ महाप्रज्ञाय नमः ॐ सर्वभौम्याय नमः ॐ अङ्गनाथाय नमः ॐ सोमाय नमः ॐ सौम्याधीश्वराय नमः ॐ पुण्यात्मने नमः ॐ पुरोहिताश्रिये नमः ॐ सर्वपुण्यज्ञानेश्वराय नमः ॐ नित्यकीर्तये नमः ॐ लङ्काहस्तननायकाय नमः ॐ यक्षाय नमः ॐ परमशान्तात्मने नमः ॐ यक्षराजे नमः ॐ यक्षीवृत्ताय नमः ॐ किन्नरेश्वराय नमः ॐ किं पुरुषनाथाय नमः ॐ खड्गायुताय नमः ॐ वशिने नमः ॐ ईशानदक्षपार्श्वस्थाय नमः ॐ वायुनामसमस्त्राश्रयाय नमः ॐ धर्ममार्गैकनिराशाय नमः ॐ धर्मसम्मुखसंस्थिताय नमः ॐ निश्वर्याय नमः ॐ धनाध्यक्षाय नमः ॐ मनुष्यधर्माणि नमः ॐ सकृताय नमः ॐ कोशलक्ष्मीसमाश्रिताय नमः ॐ धनलक्ष्मीनित्यवासाय नमः ॐ धान्यलक्ष्मीनिवासभुवये नमः ॐ अश्वलक्ष्मीसदावासाय नमः ॐ गजलक्ष्मीस्थिरालयाय नमः ॐ राज्यलक्ष्मीजगन्निदेहाय नमः ॐ धैर्यलक्ष्मीकृपाशयाय नमः ॐ अखण्डैश्वर्यसंयुक्ताय नमः ॐ नित्यानन्दाय नमः ॐ सुखाशयाय नमः ॐ नित्यतृप्ताय नमः ॐ निधिस्तारे नमः निराशाय नमः ॐ निरुपद्रवाय नमः ॐ नित्यकामाय नमः ॐ निराक्षाशाय नमः ॐ निरुपाधिकवासभवये नमः ॐ शान्ताय नमः ॐ सर्वगणपेताय नमः ॐ सर्वज्ञाय नमः ॐ सर्वसंहिताय नमः ॐ शर्वाणि करुणापात्राय नमः ॐ शतानन्दकृपालयाय नमः ॐ गन्धर्वकुलसंसेव्याय नमः ॐ सौगन्धिककुसुमप्रियाय नमः ॐ सुवर्णनगरीवासाय नमः ॐ निधिपीठसमाश्रिताय नमः ॐ महामेरुस्तरस्ताय नमः ॐ महर्षिगणसंस्तुताय नमः ॐ तुष्टाय नमः ॐ शूर्पर्णखाव्यज्येष्ठाय नमः ॐ शिवपूजारथाय नमः अनखाय नमः ॐ राजयोगसमायुक्ताय नमः ॐ राजशेखरपूजये नमः ॐ राजराजाय नमः ॐ कुबेराय नमः इति श्रीकुबेर अष्टोत्तरसम्पूर्णं सर्वे जना सुखिनो भवन्तु